ॐ नीलाञ्जनसमाभासं रविपुत्रं यजाग्रजं छायामार्तण्डशमभूतं तं नमामि शनेश्वरम्। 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 ॐ। नीलाञ्जनसमाभासं रविपुत्रं यजाग्रजम्। छायामार्तण्डसमभूतं तं नमामि शनैश्वरम्। ॐ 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 नीलाञ्जनसमाभासं रविपुत्रं यजाग्रजम्। छायामार्तण्डसमभूतं तं नमामि शनैश्वरम्। ॐ। ॐ नीलाञ्जनसमाभासं रविपुत्रं यजाग्रजम् छायामार्तण्डसमभूतं तं नमामि शनैश्वरम्। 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 ॐ नीला। नीलाञ्जनसमाभासं रविपुत्रं यजाग्रजं छायामार्तण्डसमभूतं तं नमामि शनेश्वरम्। ॐ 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 नीलाञ्जनसमाभासं रविपुत्रं यजाग्रजं छायामार्तण्डसमभूतं तं नमामि शनेश्वरम्। ॐ। नीलाञ्जनसमाभासं रविपुत्रं यजाग्रजम्। छायामार्तण्डसमभूतं तं नमामि शनैश्वरम्। ॐ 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 नीलाञ्जनसमाभासं। नीलाञ्जनसमाभासं रविपुत्रं यजाग्रजम्। छायामार्तण्डसमभूतं तं नमामि शनेश्वरम्। ॐ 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 नीलाञ्जनसमाभासं। रविपुत्रं यजाग्रजं। छायामार्तण्डसमभूतं तं नमामि शनैश्वरम्। ॐ नीलाञ्जनसमाभासं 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 रविपुत्रं यजाग्रजं। छायामार्तण्डसमभूतं तं नमामि शनैश्वरम्।